यद्भूतं यच्च भव्यम् उदामेकाश्वशेषान् यदन्येनातिरोहति एतावानश्च महिमा अतो जायांश्च पुरुषः पादश्च विश्वभूतानि त्रिपादश्चमेतं द्विति त्रिपादोर्ध्वं द्वैतपुरुषः पादस्य आवभवपुनः ततो विश्वं व्यक्राम शासनानशनेभि तस्मात्तेरागजायत विराजो बोधिपुरुषः स जातोऽत्तरिञ्चत पश्चादो भूमिमपुत्रः यत्पुरुषेण हुविना देवा जग्गमतन्मत वसन्तो अश्वासीदाज्यं विश्वायुष्मशरन्नोति सप्ताशनगुरिताय त्रिसप्तशमीनाकृताः देवा जग्गं कर्माणा आवाग्नं पुरुषं पशु तं जग्गं बहिषि पुरुषं जातमग्रतः तेन देवा अयजन्त शब्द ईशायश्चये तस्मात् जग्गात् सर्वभूतः संगीतं विषादाज्यं पशुक्षां शक्ति वायव्यम् अरुणान् कामाश्चये तस्मात् जग्गात् सर्वभूतः रीचः समानि जग्गिरे छन्दांसि जग्गिरे तस्मात् रजोतस्मात् जायत तस्मात् दश्वा जायन्त ये जुवायत गावोय जग्गिरे तस्मात् जाता अजावय यत्पुरुषं वदतु अतीना वैकल्पयन् मूकं किमश्शको बाहु गावोरु आदापुज्येते ब्रह्मणस्य मुखमाशी बाहुराजन्न वेदाः गुरु तदश्च तद्वैश्यः पद्मान् रुद्रो जायत चन्द्रमा मनसो जातः चक्षुर्सूर्यजायत मुखादिन्द्रश्चाग्निश्च प्राणातायुर्जायत नभ्वाशितन्तरिक्ष कृष्णोऽद्दो समवर्धत पद्मान् भूमिन् दिशा पुत्रान् तथा लोकान् कल्पयान् वेदाहमेतं पुरुषं महान्तं आदित्यवर्णं तमसत्कुमारी सर्वाणि रूपाणि विचित्रशीला नामानि कृत्वा अविभागं च नास्ति भागा पुरस्तात्तं तदहार लग्नो प्रतिष्ठान प्रतिष्ठस्ततस्त्र त्वमेवं विद्वान् वेद इह भवति नन्नपन्था अयनाय विद्यति यज्ञेन जग्गमायजन्तु देवाः तानि कर्माणि प्रभुनानशन् देहानाकं महिमानः पचन्ति यत्र पूर्वे सन्ता सन्ति देवाः अदवसङ्भूतकृतिवैरसाच्च विश्वकर्मणः ममभट्टादि तस्य काष्ठाविदद्रुमपेति तत्पुरुषस्य विश्वमाजानमम्ले वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेव विद्वानमेकाय भवति नन्नपन्था विद्येनायनाय प्रजापतिश्चरति गर्भे अन्तः आजायमानः बहुधा विजायते तस्य धीरा परिजानन्ति योनि मरीचीनां पदमिच्छन्ति मेधसः जो देवेत्व आतपति जो देवानां पुरहितः पूर्व जो देवेभ्यो जातः नमो रुचाय ब्रह्मणे रुचं ब्रह्मजाय मुक्त देवाग्रजतौ कुर्वन् यस्त्वैवं ब्रह्मणो विद्यात् तस्य देवा असन् पशु निश्चाति लक्ष्मीश्च पद्मो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ भक्तम् इष्टान् मनीषान् ओमो मनीषान् सर्वं मनीषान् ओम नमो भगवते शिवानन्दाय ओम नमो भगवते शिवानन्दाय ओम नमो भगवते शिवानन्दाय ओम
विश्वं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं